सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भण्डारीरामः विलासपुरजनपदे कस्मिंश्चित् ग्रामे जन्म प्राप्तवान्। 25तमे वयसि सः सैनिकत्वेन नियुक्तः जातः। द्वितीयजागतिकयुद्धकाले जपानीयान् विरुध्य प्रवर्तमाने युद्धे बलूचीदलस्य सदस्यः सन् सः रणरङ्गम् अगच्छत्। समुन्नते पर्वतशिखरे जपानीयसैन्यस्य एकं शिबिरम् आसीत्। तद् आक्रम्य नाशनीयम् इति सेनानायकैः बलूचिदलम् आदिष्टम्। तदवसरे भण्डारीरामः दलस्य अग्रभागे आसीत्। यस्मिन् शिखरे जपानीयसैन्यदलम् आसीत् तस्य आरोहणम् आसीत् नितरां कष्टसाध्यम्। भण्डारीरामः अवदत्, न शक्यते इति वाक्यम् अस्माकं कोशे नास्ति, वयं धैर्येण अग्रे गच्छामः। सर्वे पर्वतारोहणम् आरब्धवन्तः। प्रतिपदमपि कष्टम् अनुभवन्तः ते यावत् शत्रुदलस्य अनतिदूरे आसन् तावता शत्रुभिः अग्निपातः कृतः। ततः 3 सैनिकाः व्रणीताः। भण्डारीरामस्य पुरोभागस्य चर्मं दग्धं, पादश्च व्रणितः। एतस्मात् दलस्य अग्रे गमने अवरोधः जातः। किन्तु भण्डारीरामः धैर्यच्युतः न जातः। कथमपि शत्रूणां दृष्टिक्षेत्रात् आत्मनं रक्षन् सः शत्रुशिबिरसमीपम् आगच्छत्। एतद् लक्षितवन्तः शत्रवः तदुपरि ग्रेनेड् स्फोटकं क्षिप्तवन्तः। तस्य मुखे, उरसि, अन्यभागेषु च महाव्रणाः जाताः। शरीरस्य बहुभ्यः भागेभ्यः रक्तधारा निर्गता। धूल्यावृत्ते वातावरणे भण्डारीरामः धैर्येण मन्दम् अग्रे अगच्छत्। यदा शत्रुशिबिरम् अतिनिकटे दृष्टं तदा सः स्वसमीपे स्थितं ग्रेनेड् स्फोटकं शत्रुशिबिरं लक्ष्यीकृत्य अक्षिपत्। तस्मात् शत्रुशिबिरस्य स्फोटनं जातम्। 3 चतुराः मृताः। भण्डारीरामः तु चैतन्यहीनः सन् भूमौ अपतत्। तदीयं धैर्यं दृष्ट्वा प्राप्तोत्साहाः बलूचीदलीयाः सैनिकाः अग्रे आगत्य अल्पेन एव प्रयत्नेन शत्रुशिबिरं वशीकृतवन्तः। एवं सर्वथा असहायकस्थितौ स्वस्य प्राणापायम् अपि अविगणय्य अग्रेसरत्वम् अपरित्यजन् शत्रुशिबिरस्य वशीकरणस्य प्रमुखं पात्रम् अवहत् भण्डारीरामः। तस्मात् तेन विक्टोरिया शौर्यप्रशस्तिः अपि प्राप्ता। स्वातन्त्र्यानन्तरमपि तेन भारतीयसेनायां सेवा कृता।